अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। तावत् आदौ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रयागराजं प्रति गच्छेत्। त्रिवेणी संगमे कुर्यादसौ पुण्यावगाहनं, ततः अक्षयवटस्य महनीय हनुमन्मन्दिरस्य अपि दर्शनं पूजनं च कुर्यादसौ। प्रधानमंत्री नरेंद्र मोदी अद्य छात्रैः सह परीक्षा विषयिणीं कुर्यात् चर्चां। परीक्षायाः उत्तमविधिम् अथ मानसिक स्वास्थ्य विषयं च आलक्ष्य चर्चानुष्ठानं। 5 कोटितः अपि अधिकाः जनाः अद्य संवादक्रमे भवेयुः सम्मिलिताः इति सम्भाव्यमानम्। अद्य प्रभृति फ्रांस संयुक्तराज्य अमेरिका देशयोः यात्रार्थं सन्नद्धः प्रधानमंत्री नरेंद्र मोदी। प्रधानमन्त्रिणः यात्राक्रमः कृत्रिम बुद्धिमत्व, रक्षा, वाणिज्यादि क्षेत्रेषु स्यात् केन्द्रितः। एरोस्पेस इत्याख्या रक्षा प्रदर्शनी अद्य बेंगलुरु नगरे आरभ्यते। रक्षामन्त्री राजनाथ सिंहः अवदत्, भारतस्य एरोस्पेस इत्येतत् सम्बद्धः उद्योगः तीव्रगत्या प्रगतिपथे। छत्तीसगढ़े रक्तातङ्कः समाप्यमानः। बीजापुरे मृतानां संख्या 31 इति। संघर्षस्थलात् प्रभूतमात्रायां शस्त्राणि, विस्फोटकाः च आप्तानि। अथ रोहितशर्मणः विशिष्टप्रदर्शनबलात् भारतं विजयी। इंग्लैण्डदलविरुद्धं श्रृङ्खलायां भारतम् अजेयम् अग्रत्वं लब्धवत्। साम्प्रतं वार्ताः विस्तृतीकृताः। परीक्षा पे चर्चा अर्थात् अधिपरीक्षं चर्चा इत्येतस्य प्रसिद्धस्य कार्यक्रमस्य 8मं संस्करणम् अद्य आयोज्यते, यत्र प्रधानमन्त्री नरेंद्र मोदी निखिलदेशस्य छात्रैः सह संवादं साधयेत्। एतस्मिन् क्रमे कार्यक्रमस्य एतस्य आयोजनं राजधान्याः नवदिल्ल्याः सुन्दर नर्सरी इत्यत्र जायेत। अत्र सर्वेभ्यः राज्येभ्यः आगताः तत्र 36 संख्याकाः छात्राः उपस्थिताः भवेयुः, यैः सह प्रधानमन्त्री विशिष्य साक्षात् संवादं समाचरेत्। छात्रैः तावत् उच्यते यत् एतस्य कार्यक्रमस्य अनुष्ठानेन तैः परीक्षापीडात् श्रान्तिः अनुभूयते इति। फेब्रुवरी मासस्य 10मदिनाङ्कतः अर्थात् अद्य प्रभृति 14 दिनाङ्कं यावत् ऐषमः एरो इंडिया इत्याख्यस्य प्रदर्शनविशेषस्य कार्यक्रमस्य 15 संस्करणं कर्णाटकस्य बेंगलुरुनगरस्थे यलहंका क्षेत्रीये वायुसेनास्थानके समायोज्येत, यदर्थं सर्वतः सज्जताः जाताः सन्ति। अत्र कार्यक्रमे रक्षाक्षेत्रेण सह सम्बद्धाभिः प्रदर्शनीभिः सह भारतीयवायुसेनया अथ अन्यप्रतिभागिभिः वायव्यप्रदर्शनमपि अनुष्ठीयेत। अत्र तावत् HAL नाम हिन्दुस्तान एरोनॉटिक्स लिमिटेड इत्येतेन स्वदेशनिर्मितानि योद्धविमानानि, उदग्रयानानि च भव्यप्रदर्शनाय सन्नद्धानि सन्ति। एतदेव आलक्ष्य HAL इत्येतस्य मुख्यप्रबन्धनिदेशकः DK सुनीलः समसूचयत् यत् कोरोनाकालतः पश्चात् अजस्रं वारद्वयम् आयोज्यमाने एतस्मिन् वायव्यप्रदर्शनी विशेषे कार्यक्रमे हिन्दुस्तान एरोनॉटिक्स लिमिटेड इत्येतेन स्वदेश विकसित प्रविधिवैभवं विश्वसमक्षं प्रदर्श्येत इति। हेलीकॉप्टर्स है, एयरक्राफ्ट है, तो हम LUH शोकेस करेंगे जो कि अभी प्रोडक्शन में है। हमारे LSP भी बन चुके हैं और हमारा कैट्स वॉरियर जो एक UAV है वो हम शोकेस करेंगे और ALH सिविल जो है जो अभी सर्टिफिकेशन में है उसको, और मार्क 1 LCA मार्क 1 जो अभी एयरक्राफ्ट रेडी हो चुके हैं फाइटर वाले। तो ये और हमारे जितने भी प्रोडक्ट्स हैं जैसे एवियोनिक्स है, इंजन्स है, एक्सेसरीज है, ये सब हम शोकेस करेंगे। स्वदेशनिर्मितस्य योद्धविमानस्य तेजस इत्येतस्य विषये हिन्दुस्तान एरोनॉटिक्स लिमिटेड इत्येतस्य मुख्यप्रबन्धनिदेशकः DK सुनीलः न्यरूपयत् यत् बेंगलुरुक्षेत्रं समेत्य नागपुरे अपि अचिरात् संरचना संयोजन सौविध्यं समारब्धमस्ति। एतेन तावत् प्रतिवर्षं 24 संख्याकानां योद्धविमानानां निर्माणं संभवेत्। इंक्रीज्ड कैपेसिटी की बात चल रही है, तो हमने 2 लाइन हमारे बेंगलुरु में है
जो 8 और 8 बना सकते हैं, और एक तीसरा लाइन है नासिक में जो हमने सेटअप किया, करीब 500 करोड़ तक का इन्वेस्टमेंट हुआ है ऑलरेडी, और 500 करोड़ हम करने वाले हैं। तो जो नासिक वाला है ये मार्च में पहला एयरक्राफ्ट रोल आउट होगा, तो वो धीरे धीरे ये साल में 8 तक बढ़ेगा। तो 25-26 अगले साल के बाद हमारे कैपेसिटी 24 होगी। छत्तीसगढ़ राज्यस्य बीजापुर जनपदे आरक्षिणां नक्सलवादिनां च मध्ये जाते संघर्षे 31 संख्याकाः नक्सलवादिनः हताः। छत्तीसगढ़ महाराष्ट्र राज्ययोः सीमक्षेत्रे जाते एतस्मिन् संघर्षे आरक्षिबलेन एते नक्सलवादिनः मारिताः। तावत् एतस्मिन् संघर्षे 2 आरक्षिणौ हुतात्मानौ जातौ अथ 2 आहतौ अपि सूच्येते। ध्यातव्यमस्ति यत् संघर्षः एषः राष्ट्रीयाभयारण्यक्षेत्रे जातः। अभियान के दौरान आज दिनांक 9 फरवरी को प्रातः 8 बजे से लेकर अनेक बार सुरक्षा बल या माओवादी के बीच में मुठभेड़ हुई। मुठभेड़ के उपरांत इलाके का सर्चिंग में अब तक कुल 31 माओवादी का डेड बॉडी रिकवर किए गए थे। इस मुठभेड़ में हमारा 2 जवान घायल हुआ। दोनों घायल जवान की इवैक्यूएशन इंडियन एयरफोर्स की हेलीकॉप्टर के माध्यम से रायपुर में की गई। अभी दोनों जवान की स्थिति सामान्य और खतरे से बाहर है। और इस मुठभेड़ में हमारा 2 जवान, एक एसटीएफ का, एक डीआरजी का शहादत हो गई। और इस बीजापुर के नेशनल पार्क वाले एरिया में 650 से अधिक जवानों ने अनेक कैंपों से ऑपरेशन लॉन्च किया, अनेक दिनों का अभियान किया, और उसके बाद आज 31 नक्सलियों के मारे जाने की सूचना है। ये सभी वर्दीधारी थे और AK-47, इंसास, BGL लॉन्चर्स, ऐसे सारी चीज़ें, ऑटोमेटेड बड़े सारे हथियार उनसे बरामद किए गए। इस पूरे ऑपरेशन में हमारे 2 जवानों के शहीद होने की सूचना है। साथ ही साथ 2 जवान घायल हुए हैं जिनको एयरलिफ्ट किया गया है। दिल्ली विधानसभा निर्वाचने आम आदमी पार्टी इत्येतस्य पराजयात् परं दिल्ली मुख्यमन्त्रिपदासीना आतिशी इत्यसौ उपराज्यपालं VK सक्सेनावर्यं मिलित्वा स्वत्यागपत्रं प्रदत्तवती। उपराज्यपालवर्यः त्यागपत्रमेतत् स्वीकृत्य तां नूतनप्रशासनस्य सङ्घटनं यावत् पदे तथैव स्थातुमुक्तवान्। ध्यातव्यमस्ति यत् अरविन्द केजरीवालस्य मुख्यमन्त्रिपदत्यागानन्तरम् आतिशी गतवर्षस्य सेप्टेम्बर् मासस्य 21 दिनाङ्के दिल्ल्याः मुख्यमन्त्रित्वं निभालयति स्म। आतिशी इत्यसौ दिल्ल्याः मुख्यमन्त्रिपदासीना तृतीया महिला आसीत्। तस्याः पूर्वं भाजपानेत्री सुषमा स्वराजः, कांग्रेसनेत्री शीला दीक्षितः च मुख्यमन्त्रिपदे आरूढे आस्ताम्। दिल्ली विधानसभा निर्वाचने साम्प्रतिके तावत् भाजपा इत्येतस्य दलस्य उत्तमप्रदर्शनक्रमे आम आदमी पार्टी इत्येतस्य अरविन्द केजरीवाल, मनीष सिसोदिया इत्येतौ समेत्य अन्ये अपि नेतारः पराजिताः। परन्तु मुख्यमन्त्रिपदासीना आतिशी इत्यसौ अथ त्रयः मन्त्रिणः गोपाल राय, मुकेश अहलावत, इमरान हुसैन इत्येते स्वविजयेन दलस्य विश्वसनीयतां कथञ्चित् सन्धारितवन्तः। दिल्ली विधानसभा निर्वाचने प्रकृष्ट विजयावाप्तेः पश्चात् साम्प्रतम् उपवेशनानुष्ठानानि समारब्धानि सन्ति। दिल्ल्याः भाविनः मुख्यमन्त्रिणः मन्त्रिमण्डलस्य च विषये गृहमन्त्री अमितशाहः महत्त्वपूर्णं समुपवेशनं ह्यः अनुष्ठितवान्। भाजपा इत्येतस्य दलस्य नेता तरुण चोघ इत्यसौ उक्तवान् यत् दिल्ल्याः आपदा नाम्ना प्रसिद्धम् आप इति दलं दिल्लीं प्रवञ्चितवत् अथ एतदर्थं दिल्ल्याः जनता सम्पूर्णदलार्थं दण्डं प्रदत्तवती इति। असौ अवदत् यत् केजरीवालस्य असत्यस्य आडम्बरस्य च राजनीतेः अध्यायः समाप्तिं गतः अस्ति अथ एतया एव रीत्या पञ्जाबराज्यस्य जनाः अपि आपदा इत्यतः मुक्तिम् अभिलषमाणाः सन्ति इति। हरियाणा राज्यस्य मुख्यमन्त्री नायब सिंह सैनी इत्यसौ दिल्ली विधानसभा निर्वाचने भाजपा दलीयं विजयम् आलक्ष्य दलीयनेतृषु मिष्टान्नवितरणं विहितवान्। असौ नवदिल्लीस्थिते हरियाणा भवने दलीयकार्यकर्तृभिः सह 27 वर्षेभ्यः परं दिल्ल्यां भाजपा दलीयं विजयमुपलक्ष्य हर्षं प्रकटितवान्। तेन दिल्ली विधानसभा निर्वाचनप्रचारकाले एव उद्घुष्टमासीत् यत् फेब्रुवरी मासस्य 8 दिनाङ्के भाजपा इत्येतस्य विजयस्य अनन्तरम् असौ मिष्टान्नवितरणस्य आयोजनार्थं दिल्लीम् आगमिष्यति इति। अथ महाकुम्भसम्बद्धाः वार्ताः।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या महाकुम्भसमायोजनक्रमे अद्य त्रिवेणीसङ्गमे पवित्रम् अवगाहनं विधातुं प्रयागराजं गच्छति। एतस्मिन् समये उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अपि राष्ट्रपतिवर्यायाः स्वागतार्थम् उपस्थितः भवेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या आङ्किकीय महाकुम्भानुभवकेन्द्रं प्रति अपि गच्छेत्। तावत् राष्ट्रपतियात्राम् एतामुद्दिश्य प्रयागराजे सुरक्षाव्यवस्थाः इतोपि दृढाः विहिताः सन्ति। प्रयागराजस्थले दिव्यस्य महाकुम्भस्य समायोजनं भव्यतया जायमानमस्ति। साम्प्रतं यावत् प्रायः 240 कोटिसङ्ख्यातः अपि अधिकाः भक्ताः सङ्गमे स्नानं सम्पादितवन्तः। जनवरी मासस्य 13 दिनाङ्कतः नाम पौषपूर्णिमा इत्यतः आरब्धं महाकुम्भमेलकमाश्रित्य सम्पूर्णे अपि देशे सनातनगौरवभावः संवर्धितः संवर्धमानः च दरीदृश्यते। भारतेन इंग्लैंड दल विरुद्धं क्रिकेट क्रीडायाः 20-20 प्रारूपपरायां श्रृङ्खलायां प्रकृष्टात् विजयात् पश्चात् त्रिस्पर्धान्विता एकदिवसीया श्रृङ्खला अपि सहप्रभुत्वं जिता। ह्यः कटकनगरस्य बाराबती क्रीडाङ्गणे भारतेन चतुस्तोभरक्षापूर्वकम् इंग्लैंड दलं पराजितं। भारतेन विजयार्थम् अपेक्षितं 5,300 धावनाङ्करूपं लक्ष्यं दलनायकस्य स्पर्धाक्रीडकरूपपुरस्कारार्जकस्य च रोहितशर्मणः उत्कृष्टशताधिकाङ्कैः सरलायितं सिद्धम्। एवं त्रिस्पर्धान्वितायाम् एकदिवसीयां श्रृङ्खलायां स्पर्धाद्वयं विजित्य भारतेन अजेयम् अग्रेसरत्वम् आसादितमस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।